सुहवेदनाम्ने सुहवेदुनाम्ने स्वादुर्मित्राय वरुणाय वायवे। क्षत्रुभ्यः संग्रहेतुभ्यश्च नमो भवाय रुद्राय नमः शर्वाय नमः भवतये नमः भागीरथैवाय दिगन्धाय नमः कवर्धने दक्षत्रकेशाय नमः सहस्राक्षाय शतधन्वने नमाय निशाय दिभित्ताय नमो नेहृत्तमाय देशमने नमो ह्रस्वाय नवामनाय नमः बृहते वर्षीयसे नमः वृद्धाय नमः नमो अग्र्याय प्रथमाय नमः आदमेधाय नमः शीघ्राय हरेभ्याय नमः कल्याय नमः स्तोत्राय नमः नमो वन्याय दक्षाय नमः श्रवाय प्रदे श्रवाय नमः आशुषेणाय दायुवधाय नमः शूराय दावविन्धते नमो धर्मिणे नमरोधिने नमो विधिने वज्रे नमः श्रुताय श्रुतसेनाय नमो दन्दभ्याय अनन्याय नमो चक्रमन्त्राय नमो रूपाय प्रहिताय नमो निहिङ्गिने धेयुमते नमस्तीक्ष्णेषु वेद युद्धे नमस्वायुधाय सरस्याय नमो नाद्याय वै हन्ताय नमः कोप्याय वज्ञाय नमो वर्ष्याय वर्षाय नमो मेघ्याय नमो हर हर नमः सोमाय रुद्राय नमः ताम्राय रुणाय नमः शङ्गाय पशुपतये नमः अग्राय भीमाय नमो अग्रे वधरावन्दश्च भूयापुंसश्च विशो रुद्राविदस्थिरे तेषां सहस्रयोजने वसन्नाजन्मसे नमो रुद्रेभ्यो ये पृथिव्याङ्गेऽन्तरिक्षे दिवेशावन्नम्बादो वर्षमिषमस्तेभ्यो दशप्राशेर दश दक्षिणा दश प्रदेशेऽर्थशोदेशेऽर्थशोर्मास्तेभ्यो नमस्तेनामडयन्तरीन्द्रिस्माश्वनात्ते स्थितं भोजम्भे तदामि त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात्।